श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः इरवै आरव दशकं श्रीमन्नारायणीयं श्रीमन्नारायणीयं षड्विंशतितमं श्री दशकं गजेन्द्रमोक्षम् इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् तत्सेवायं मग्नधीरोलुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् इन्द्रद्रुम् इन्द्रद्युम्नः पाण्ड्यखण्डादिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् तत्सेवायां मग्नधीरोलुलोके नैवागस्त्यं प्राप्नमातिथ्यकामम् कुम्भोद्भूतिस्संहृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति क्षिप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं तत्स्मृतिव्यक्तिधन्यम् कुंभदूति संभृत क्रोधभ स्तब्धात्मा हस्ति भजेति क्षिवा थैनम प्रत्यगत्सोपिले हस्तीन्द्रम तस्मृतिधन्य दुग्धा बोधेमजिकूटे क्रीडन शैलेयु तपोयम् श्वेशाभिहि सर्वान् जन्तु नत्यवर्तिष्ठशक्त्या त्वद्भक्तानाम् कुत्रनोत्कर्षलाभः दुग्धां बोधेर् मध्यभाजे कृतिक त्रिकूटे क्रीडन शैलेयु तपोयम् वशाभिहि सर्वान् जन्तु नत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्ेन स्थेम्नादिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तःसरस्यां यूथैः सार्धं स्वे नस्थेम्नादिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तःसरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे हूहुस्तावद्दे शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोसिक्स्वकानां हूःस्तावद्देवलस्यापि हु शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थ्यं हि श्रान्तिदोसिस्वकानाम् तत्सेवाया वै भवार्दुर्निरोधं युध्यन्तं तं वत्सरानां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं यथास्त्वं तत् वै भवर्दुर्निरोधं युध्यन्तं तं वत्सरानां सहस्रं प्राप्ते काले त्वत्पदैकाग्रसिद्ध्यैर्न्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन। पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं परात्मन् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डाक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्थं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मा शै ब्रह्माशाद्यैर्नाहमित्यप्रयाति सर्वात्मा त्वं भूरिकारुण्यवेगात् ताक्षारूढः प्रेक्षितो भूः पुरस्तात् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाति सर्वात्मा त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारिः गन्धर्वेऽस्मिन्मुक्तशापे सहस्ते त्वत्सारूप्यं प्राप्य दे स्म हस्तेन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन्मुक्तशापे स हस्ते त्वत्सारूप्यं प्राप्य दे दीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्चप्रगेयो गेयाः सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णोपाहि वातालयेश एतद्वृत्तं त्वाञ्च प्रयोगा प्रगेयो गायास्सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्यैनं तेन सार्धं गतिस्त्वं धिष्ण्यं विष्णोपाहि वातालयेश నారాయణ అఖిల నమస్తే శ్రీహరయే నమీ షడ్వింశదశకం సంపూర్ణం నా ఈ నారాయణీయంలోని దశకాలు ఇంకా వినాలనుకుంటే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి మీ వి ప్రసన్నలక్ష్మి